सर्वेभ्यः नमो नमः सुस्सायं च। अद्य ह्यः राशेः विषये बहु किञ्चित् पठितवन्तः चेदपि तत्र परीक्षामध्ये यदि वृषभराशेः राशेः अधिपः कः इति प्रश्नः आगच्छति चेत् वयं जानीमः शुक्रः इति। किन्तु तत्र तावुरिराशेः अधिपः कः इति पृच्छति चेत् जानाति वा? न जानाति। अतः राशीनाम् अपरनामानि अपि ज्ञातव्यानि। तदद्य पठामः। मेषराशेः अपरनामानि सन्ति अजः, छागः, बस्तः, क्रियः, आद्यः, प्रथमः चेति। एवं वृषभराशेः अपरनामानि सन्ति ऋषभः, वृषः, उक्षा, गो, तावुरु, गोवृषभः, तावुरि, द्वितीयम् इति। मिथुनराशेः अपरनामानि सन्ति वीणा, यमः, यमलः, युग्मं, द्वन्द्वं, नृमिथुनः, जूतुमः, तृतीयः चेति। कर्कटराशेः अपरनामानि सन्ति कर्कः, कुलीरं, कटकं, चतुर्थी चेति। सिंहराशेः नामद्वयमेव वर्तते। सिंहराशेः लेयः, पञ्चमी चेति। कन्याराशेः स्त्री, पार्थोनः चेति नामद्वयं वर्तते। तुलाराशेः तौलिः, वणिक् चेति नामद्वयं वर्तते। वृश्चिकराशेः कीटः, कोर्पिः चेति नामद्वयं वर्तते। धनुराशेः अश्वः, तौक्षिकः, धनुर्धरः चेति नामानि सन्ति। मकरराशेः नक्रः, मृगास्यं, मृगमुखम्, एनम्, आकोकेरं, मृगः चेति अपरनामानि सन्ति। कुम्भराशेः हृद्रोगः, खडः, कुटः, निपः चेति अपरनामानि सन्ति। मीनराशेः चेद्धसि, इद्धसि, छषः, अन्त्यः चेति अपरनामानि सन्ति। अत्र मेषराशेः स्थाने मेषः, अजः इत्यस्य पर्यायपदानि आगच्छन्ति। वृषभराशेः स्थाने वृषभस्य पर्यायपदानि आगच्छन्ति। पुनः कर्कटकस्य स्थाने कर्कटः, कर्किडः, कर्किटकः, कर्किः एवं रूपाणि अपि भवन्ति। सिंहराशेः स्थाने सिंहशब्दस्य सिंहस्य समानार्थकपदानि यानि सन्ति तानि सर्वाणि आगच्छन्ति। कन्याराशेः स्थाने कन्यायाः समानार्थकशब्दाः आगच्छन्ति। वृश्चिकराशेः स्थाने
वृश्चिकस्य शब्दाः भवन्ति क्षम्यतां। धनुराशेः स्थाने धनोः अश्वस्य च समानार्थकशब्दाः भवन्ति। इतोपि राशेः अपि अपरनामानि सन्ति। राशेः स्थाने स्थानं, क्षेत्रं, गृहं, धाम, वेश्मं, भवनं चेति रूपाणि अपि प्रयुज्यन्ते। पुनः भं ऋक्षम् इति पदद्वयं वर्तते। तस्य द्वयोः पदयोः राशिः नक्षत्रम् इति अर्थद्वयं वर्तते। भम् इत्यस्य राशिः इत्यपि अर्थः भवति, नक्षत्रम् इत्यपि अर्थः भवति। एवमेव ऋक्षम् इत्यस्य राशिः इत्यपि अर्थः वर्तते, नक्षत्रम् इत्यपि अर्थः वर्तते। चन्द्रः तत्र प्रत्येकं राशिमध्ये चरति खलु, तदानीं तत्र प्रत्येकं राशिमध्ये चन्द्रः प्रत्येकं भिन्न दिशि वर्तते। तदेकं श्लोकरूपेण वदामि। मेषे च सिंहे धनुषीन्द्रभागे वृषे च कन्या मकरे च याम्ये युग्मे तुलायां च खडे प्रतीच्यां कर्कालिमीने दिशि चोत्तरस्याम्। तत्र इन्द्रभागम् इत्युक्ते पूर्वदिक् उत प्राची, याम्यम् इत्युक्ते दक्षिणदिक् उत अवाची, प्रतीची इत्युक्ते पश्चिमदिक्, उदीची इत्युक्ते उत्तरदिक्। तर्हि मेषराशौ, सिंहराशौ, धनुराशौ चन्द्रः पूर्वदिशि वर्तते। वृषभराशौ, कन्याराशौ, मकरराशौ चन्द्रः दक्षिणदिशि वर्तते। मिथुनराशौ, तुलाराशौ, कुम्भराशौ चन्द्रः पश्चिमदिशि वर्तते। कर्कटराशौ, वृश्चिकराशौ, मीनराशौ चन्द्रः उत्तरदिशि वर्तते। तद् रोटेशन् रूपेण ज्ञातुं शक्यते। कथमिति चेत् मेषः पूर्वं, वृषभः दक्षिणं, मिथुन पश्चिम, कर्कट उत्तर। पुनः सिंहः पूर्वं, कन्या दक्षिण, तुला पश्चिम, वृश्चिक उत्तरदिक्। एवं पूर्व दक्षिण पश्चिम उत्तर, पूर्व दक्षिण पश्चिम उत्तर एवं गच्छति। पुनः ह्यः उच्चक्षेत्रस्य विषये उक्तवती, एकवारं दर्शयामि। स्वक्षेत्रम् आदौ द्रष्टुं शक्यते वा? अत्र मेषराशेः कुजः, वृषभराशेः शुक्रः, पुनः मिथुनराशेः बुधः, कर्कराशेः चन्द्रः, सिंहराशेः सूर्यः, कन्याराशेः बुधः, तुलाराशेः शुक्रः। अत्र पश्यतु, अत्रापि शुक्रः, अत्रापि शुक्रः।
अत्रापि बुधः अत्रापि बुधः केवलं चन्द्रः सूर्यः सिंहराशौ सूर्यः कर्कराशौ चन्द्रः तस्य पूर्वं बुधः अतः अधोभागे अपि बुधः अत्र शुक्रः अत्रापि शुक्रः अत्र कुजः अत्रापि कुजः कुजः कुत्र कुत्र भवति मेषराशौ पुनः वृश्चिकराशौ अनन्तरम् अत्रापि गुरुः अत्रापि गुरुः अर्थात् गुरुः धनुराशौ पुनः मीनराशौ मध्ये मकरराशौ कुम्भराशौ च शनिः अधिपः भवति एवं स्वक्षेत्रम् अनन्तरम् उच्चक्षेत्रम् उच्चक्षेत्रं मेषराशौ सूर्यस्य उच्चक्षेत्रमस्ति मेषराशिः तत्रापि मेषस्य दशम दिनाङ्के एव मेष मासे दशमदिनाङ्के एव किं तापः सूर्यतापः अधिकं बहु भवति किमर्थं तस्मिन् दिने सूर्यः तावत् उच्चस्थाने वर्तते इत्यर्थः एवं मेषराशिः सूर्यस्य उच्चक्षेत्रं वर्तते वृषभराशिः चन्द्रस्य उच्चक्षेत्रं वर्तते तत्रापि वृषभराशेः तृतीयदिने चन्द्र तद् बहु शैत्यं भवति तदानीं पुनः कर्कराशि गुरोः उच्चक्षेत्रं कर्कराशिः भवति तत्रापि पञ्चमदिनाङ्के बहु उच्चस्थाने भविष्यति गुरुः कर्कराशेः 5 डिग्री मध्ये बहु उच्चस्थाने भविष्यति बुधस्य उच्चक्षेत्रं वर्तते कन्या तत्रापि कन्यायाः 15 डिग्री मध्ये एवं तुला राशिः शनेः उच्चक्षेत्रं भवति शनिः 20 डिग्री एवं कुजस्य उच्चक्षेत्रं भवति मकरः तत्रापि मकरराशेः 28 डिग्री मध्ये बहु उच्चस्थाने भविष्यति नीचक्षेत्रम् एतेषां 7म राशिः भवति इत्युक्ते सूर्यस्य उच्चक्षेत्रं मेषः अस्ति चेत् नीचक्षेत्रम् अत्र भवति अत्र चेत् तुला वृषभस्य उच्चक्षेत्रं क्षम्यतां चन्द्रस्य उच्चक्षेत्रं वृषभः चेत् नीचक्षेत्रं वृश्चिकः भवति जस्ट ऑपोजिट एवं गुरोः उच्चक्षेत्रं कर्कः चेत् नीचक्षेत्रम् अत्र भवति मकरः एवं बुधस्य उच्चक्षेत्रं कन्या चेत् नीचक्षेत्रम् अत्र भवति शुक्रः एवं शनेः नीचक्षेत्रम् उच्चक्षेत्रं तुला चेत् नीचक्षेत्रम् ऑपोजिट मेषः भवति इतोपि कः अस्ति
कुजस्य उच्चक्षेत्रं मकरः चेत् नीचक्षेत्रं ओपोसिट् कर्कः भवति। पश्यतु, इतः ओपोसिट्। एवं शुक्रः पूर्वं उक्तवती खलु, शुक्रस्य उच्चक्षेत्रं मीनः वर्तते। तत्रापि मीनराशेः 27 डिग्री मध्ये बहु उच्चस्थाने भविष्यति शुक्रः। मीनराशिः उच्चस्थानं चेत् नीचक्षेत्रं कुत्र भवति? कन्या भवति, ओपोसिट्। अतएव अत्रापि दृश्यते। नीचक्षेत्रं डिग्री तु समानमेव। तत्रापि सूर्यः 10 डिग्री मध्ये बहु नीचस्थाने भवति, चन्द्रः 3 डिग्री मध्ये बहु नीचस्थाने भवति, एवं गच्छति। एवं स्वक्षेत्रं नीचक्षेत्रं सर्वम् उक्तं खलु। तर्हि राशिविषये सामान्यं सर्वमुक्तमिति मन्ये। धन्यवादः।